व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यं रीत्यामुखपटले संबद्धा समेऽपि विद्वांसाः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। मान्यः साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य तृतीयपादस्य विचारः चलति। तत्रापि कुत्सिते इति सूत्रस्य विचारः प्रचलति। अनन्तरम् अद्य ठाजादा वूर्ध्वद्वितीयादचः इति सूत्रस्य अपि व्याख्यानं भविष्यति। अत्र या कारिका तत्र दत्ता वर्तते भाष्यकारपक्षतः स्वार्थमविधाय शब्दो निरपेक्षो द्रव्यमय समवेतम् समवेतस्य च वचने लिंगम वचनम विभक्तिंच अभिधायतान् विशेषान् अपेक्षमाणश्च कृत्स्नमात्मानं प्रियकुत्सनादिषु पुनः प्रवर्ते असौ विभक्त्यन्तः इत्यस्य विचारः सम्यक्तया कैयटेन कृतः यथा पूर्वदिने उक्तमासीत्। अत्र कैयटः एतस्य व्याख्यानं कुर्वन् अतीव शोभनतया स्वीयान् विचारान् प्रास्तौत्। तत्र या पंक्तिः वर्तते अविधायतान् विशेषान् अपेक्षमाणश्च कृत्स्नम् आत्मानम्, अत्र तान् विशेषान् इति पदमादाय कैयटः व्याख्याति यत् लिंगादीनां तान् विशेषान् अर्थात् लिंगादीनाम् एव अत्र परामर्शः भवति तान् इति पदेन, अर्थात् लिंगवचन विभक्ति विभक्त्युक्ते कारकक्रमादित्ये भवति। तो लिंगस्य पुंस्त्व स्त्रीत्व नपुंसकत्व एवं लिंगम वचनम एकत्वं द्वित्वं बहुत्वं विभक्ति कारकादि अर्थात कर्तृ कर्म करण संप्रदान अपादान अधिकरण आदि। क्वचित लिंग संख्या कारकाण्येव स्वार्थः इत्यपि भवति। यथा प्रातिपदिक विषये उक्तं वर्तते प्रातिपदिकार लिंग परिमाण वचन मात्रे प्रथमा इत्यत्र कानिच तत्र प्रातिपदिकार के च प्रातिपदिकार्थाः भवन्ति इति जिज्ञासायां तत्र स्वार्थ द्रव्य लिंग संख्या कारकम् एति भवन्ति। स्वार्थ इत्युक्ते जातिः, द्रव्य इत्युक्ते व्यक्तिः, लिंग संख्या कार एते सर्वे स्वार्थाः भवन्ति। यथा पुमान् स्त्री पुमान् नपुंसकम् एका द्वौ बहुवः कर्म करणं संप्रदानम् एतत् सर्वं भवति। प्रवृत्ति निमित्त लिंग संख्या व्यतिरिक्त लिंग संख्याभिधानम यत्र, प्रवृत्ति निमित्त लिंग संख्या व्यतिरिक्त अर्थात प्रवृत्ति निमित्तम यत्र केवल लिंगमेव वर्तते केवलं संख्यैव वर्तते। यदा पुंस शब्दः अस्य प्रवृत्ति निमित्तमेव पुंस्त्वलिंगं भवति, स्त्री शब्दः क्लीब शब्दः एतेषां तथैव स्थितिः वर्तते। एवं संख्या प्रवृत्ति निमित्तकत्वं भवति एकः द्वौ बहवः त्रयः चत्वारः इत्यादयः। तद्व्यतिरिक्त येषां यथा घटादि शब्दानां यल्लिंगम या च संख्या तस्य विधानं यत्र भवति तद्विषये तद्वर्तते यथा सनपुंसकः अभवत्
इति अत्र लिङ्गस्य कथनं वर्तते। यथा समाहारे नपुंसकम् इति एवं रूपेण गावा विंशतिः, अत्र विंशतिः इति संख्या अत्र उच्यते। यत्र तु प्रवृत्तिनिमित्त व्यतिरिक्त लिंग संख्या असंभवः वर्तते। यथा स्त्री पुमान् एकः द्वौ बहवः, स्त्री पुमान् अत्र प्रवृत्तिनिमित्त व्यतिरिक्त लिंग संख्या अत्र असंभवा वर्तते। स्त्री शब्दे, पुंस शब्दे, क्लीव शब्दे एवं अत्र प्रवृत्तिनिमित्त व्यतिरिक्त संख्या यस्य असंभवा वर्तते, यथा एकः द्वौ बहवः इत्यत्र, तत्र पुनः लिंग संख्ययोः अत्र अविधानं न भवति। अत्र एवं लोकेपि दृश्यते। यथा लोके पदात् उच्चरितात् युगपदे वेते पंचार्थाः प्रतीयन्ते। कथमिति? शब्दस्य विरम्य व्यापाराभावात्। शब्दः विरम्य विरम्य एकम एकम अर्थं न प्रस्तौति, सहैव स्वार्थान् प्रस्तौति शब्दस्य विरम्य व्यापाराभावात्। तथापि अन्वय व्यतिरेकाभ्यां शास्त्रे संव्यवहाराय कल्पिताभ्यां प्रातिपदिकस्य अप्रयोगार्हस्य कल्पिताम् अर्थवत्तां कल्पित न्यायवशात् क्रमवतीम् आश्रित्य एवं कथनं वर्तते यत् तत्पूर्वं जातिः, अनन्तरं व्यक्तिः, अनन्तरं लिंगं, संख्या, कारकम् एतेषां क्रमशः प्रतीतिः भवति। तत्र कारणमपि वर्तते। एकः न्यायः भवति, नागृहीत विशेषणा बुद्धि विशेष्ये उपसंक्रामति। तो विशेष ज्ञानात् पूर्वं विशेषण ज्ञानम् अपेक्षते। यथा कश्चन घटं पश्यति तर्हि से नीलं, रक्तं, कृष्णं वा रूपं पूर्वं पश्यति, अनन्तरं घटं पश्यति इति व्यवहारेपि दृश्यते। पूर्वं तस्य रूपं वयं पश्यामः, अनन्तरं तं चिनुमः, अयमेव अयञ्जनः, परिचिनुमः तं जनं। तो नागृहीत विशेषणा बुद्धि विशेष्यम् उपसंक्रामति एवं रूपेण तत्र अयं न्यायः वर्तते। तो किं भवति अनेन? पूर्वं स्वार्थाभिधानं भवति। स्वार्थाभिधानं पूर्वं भवति, पश्चात् तत्तादृश स्वार्थ विशिष्टस्य यद् लिंगादिकं वर्तते, लिंग संख्या कारकाद्याश्रयत्वेन यद् द्रव्यं वर्तते तस्य द्रव्यस्य कथनं भवति। ततः भेदापेक्ष बहिरंग संख्यापेक्षया लिंगम अंतरंग भवति। अतः पूर्वं तत् अवधीयते। लिंगस्य अनन्तरं संख्या विधेया भवति, तर्हि संख्या विधीयते। सा हि विजाति क्रियापेक्ष साधनापेक्षया तुल्य जाति क्रियापेक्षात् सा अंतरंगा वर्तते संख्या। अतः संख्या विधानं भवति। यदा संख्यायाः अभिधानं संजातं तदा संख्या विधानस्य अनन्तरं कारकाभिधानं भवति। तो एतान् विशेषान् अभिधाय स्वार्थदिव्यलिंग संख्या कारक यत् पंचकं वर्तते तद्वृत्तं यत् पदं कृत्स्नम् आत्मानम् अपेक्षमाणः सः शब्दः तत्र ये बाह्यार्थाः वर्तन्ते, कुत्सनादयः अर्थाः, तेषु प्रवर्तते। प्रिय शब्दः, कुत्सन शब्दः, एवभूतः। एवभूतः शब्दः कदा प्रवर्तते? विभक्त्यन्तः कृत्स्नम् आत्मानम् अपेक्षमाणः शब्दः प्रिय कुत्सनादिषु विभक्त्यन्तः पुनः प्रवर्तते। तते प्रिय कुत्सनादिषु पुनः प्रवर्तते असौ विभक्त्यन्तः। किं तात्पर्यम् एतस्य वर्तते? एतस्य तात्पर्यम् अस्ति पुनः शब्दः अत्र प्लु इत्यर्थे वर्तते। पुनः शब्दः तु शब्दस्य अर्थे वर्तते विभक्त्यन्तस्तु, अतः विभक्त्यन्तस्तु कुत्सनादिषु प्रिय कुत्सनादिषु अर्थेषु प्रवर्तते इत्यर्थः। अत्र कुत्सित शब्दः किं सर्वोऽपि ग्राह्यः अथवा कश्चन विशेष कुत्सः शब्दः ग्राह्यः? किमत्र करणीयमस्ति? कैयटः अत्र समादधाति यत्
यत्र कुत्सितत्वं कुत्सित शब्द प्रवृत्ति निमित्त व्यतिरिक्तं वर्तते तत्रैव तस्याः कुत्सायाः ग्रहणं भवति। अतएव कैयटः कथयति कुत्सित शब्द प्रवृत्ति निमित्त व्यतिरिक्तायां कुत्सितत्वस्य कुत्सायां अत्र क प्रत्ययः उपपन्नः भवति सिद्ध्यति इत्यर्थः। यथा प्रकृष्टतमः इति प्रकृष्टस्य प्रकर्षेतमः प्रत्ययः तथैव कुत्सितत्वं यदा कुत्स्यते अर्थात अधिका कुत्सा भवति नास्य सम्यक् कुत्सितत्वं तो कुत्सित तदा कुत्स्यते अस्य सम्यक् कुत्सितत्वं नास्य सम्यक् कुत्सितत्वं तदा प्रत्ययः भवति। एवं रूपेण अत्र कैयटः एतस्य व्याख्यानं कृतवान्। अत्र कैयटः मतान्तरम् अपि प्रास्तौत्। सः कथयति यत अनिर्धारित विशेष धर्म निबंधना कुत्सा कुत्सित शब्द प्रवृत्ति निमित्तम् अर्थात कुत्सित इति शब्देन कथं भूता कुत्सा प्रवर्तते ज्ञायते उपतिष्ठते इति पूर्वं ज्ञातव्यं वर्तते। अन्ये तु इत्यादिना अत्र कैयटः कथयति अनिर्धारित विशेष धर्म निबंधना कुत्सा कुत्सित शब्द प्रवृत्ति निमित्तं वर्तते। यस्य धर्मः स्वरूपम् अनिर्धारितं विद्यते एतावती एव कुत्सा एवं रूपेण तस्य निबंधनं नास्ति। अनिर्धारित विशेष धर्म निबंधना कुत्सा कुत्सित प्रवृत्ति निमित्तं वर्तते। यथा ब्रह्महत्या विशेष निबंधना कुत्सा या वर्तते सा प्रत्यय निबंधना वर्तते। तो प्रत्यय निबंधनं तत्र वर्तते तस्य प्रत्ययस्य सत्वात् अत्र भवति। यतो हि तत्र सूत्रं वर्तते एतस्य कृते येन तादृशी कुत्सा तत्र प्रतीयते। तत्र सूत्रमस्ति यत् सूत्रं क्विप् प्रत्ययं विदधाति। किञ्च तत् सूत्रमस्ति तत्सूत्रं वर्तते ब्रह्म भ्रूण वृत्तेषु किप्। तो ब्रह्म भ्रूण वृत्तेषु किप् यत् सूत्रं वर्तते तत् ब्रह्मणि उपपदे भ्रूणे उपपदे वृत्ति उपपदे हन धातुः किप् प्रत्ययं ददाति तेन ब्रह्मः भ्रूणः वृत्तः एते प्रयोगाः तत्र सिद्ध्यन्ति। तो अत्र या कुत्सा वर्तते ब्रह्म भ्रूण वृत्तेषु किप् प्रत्यय विषये सा च कुत्सा कीदृशी वर्तते। अत्र निर्धारित संबंध विशेषा वर्तते ब्रह्महत्यादि विशेष निबंधना एषा कुत्सा वर्तते तस्य प्रवृत्ति निमित्तं तदस्ति। एवमेव तत्र किमस्ति तत्र सा कुत्सा प्रत्ययेन प्रतीयते किप् प्रत्ययेन। एवं अनुकंपितकः इत्यत्रापि प्रयुक्त धर्मे अनुकंपायां प्रवृत्ति निमित्त व्यतिरिक्तायामेव क प्रत्ययः भवति। यत्र अनुकंपार्थः प्रवृत्ति निमित्तत्वेन नास्ति तत्रैव विधीयते। यत्र तु शब्देनैव सः अर्थः प्रवृत्ति निमित्तत्वेन प्रतीयते तदा तत्र क प्रत्ययः न भवति इति अन्ये तु इति मतं प्रास्तौत् कैयटः। अनन्तरं केचित् मतं प्रस्तौत् तत्र दर्शयति निरपेक्षत्वं शब्दस्य स्वार्थादि पंचकाविधाने मुख्य सत्तानपेक्षणात्। तो स्वार्थादि पंचकाविधाने मुख्य सत्तानपेक्षणात् शब्दस्य निरपेक्षता तिष्ठति। ब्रह्महत्यादि शब्दाः एते ये वर्तन्ते
ते विशेष निबंधनः वर्तते। तत्र या कुत्सा सा विशेष निबंधना कुत्सा वर्तते। कथमिति तत्र एवमस्ति स्वार्थादिपञ्चकाविधानत्वं तेन बुद्ध्योपरूढ उपचारितार्थ सत्ता मात्रापेक्षणात् अत्र एतस्य कथनं भवति। तत्र यदा स्वार्थादिपञ्चकस्य अभिधानं भवति अनन्तरं कुत्सादिः भवति। अतः कुत्साद्यर्थ संबंध समये एते स्वार्थादयः कुत्साद्यर्थ परिज्ञानाय हेतवः भवन्ति इति वक्तव्यम्। एवमस्ति। अतएव कैयटः अत्र केचित् मतेन कथयति तत्र परिसमाप्त स्वार्थादिपञ्चकस्य पदस्य कुत्सादिषु प्रवृत्तिः यस्मात् स्वार्थादयः कुत्सादि हेतवः भवन्ति इत्युक्तवान्। अग्रे तावत् कथयति तथा हि कश्चित् स्वार्थकुत्सया कुत्स्यते पटुकः। यदा कश्चित् स्वार्थकुत्सया कुत्स्यते तदा यथा कुत्सितः पटुः तस्मात् पटुशब्दात् अत्र क प्रत्ययः भवति कुत्सिते इति सूत्रेण पटुकः भवति। एवं पंडितकः इति भवति। कश्चित् लिङ्गेन अपि भवति। प्राप्य गाण्डीव धन्वानं विद्धि कौरवकाः स्त्रियः इति एतत् पदं वर्तते। गाण्डीव धन्वानम् अर्जुनं प्राप्य कौरवकाः स्त्रियाः गाण्डीव धन्वानं प्राप्य विद्धि। अत्र किमस्ति कौरवकाः इति वर्तते। कुत्सिताः कौरवाः इति कौरवकाः स्त्रियः, कौरवकाः स्त्रियः कुत्सिताः इत्यर्थः। अर्थात् ताः सर्वाः विधवा विहिताः इति कृत्वा कदाचित् संख्यया यथा इदम् एककम् एव शतम्। एककं शतम् इत्यस्य तात्पर्यं किं वर्तते? अर्थात् शतभरणे यद् दुःखं तत् एकस्य भरणे वर्तते इति शतत्वारोपेण अत्र कुत्सा गम्यते। यत्र प्रवृत्तिनिमित्त कुत्सा न संभवति एवमेव अपि वर्तते। यथा देवदत्त शब्दः डित्थ शब्दः, देवदत्तेन देव शब्दस्य प्रतीतिः भवति, तत्र प्रवृत्तिनिमित्तत्वेन कुत्सा न भवति। तत्र तस्य धर्मस्य संबंधे सति कुत्सा तत्र प्रतीयते। अतः कुत्सा देवदत्तः देवदत्तकः, कुत्सा डित्थः डित्थकः इति भवति। तत्र विधेय सहचरित धर्मान्तराश्रय कुत्साश्रयः प्रत्ययः अत्र भवति। अर्थात् स्वार्थादि अर्थान् अभिधाय तत्र देवदत्त शब्दः कुत्सादिषु अर्थेषु तत्र प्रवर्तते। एवं रूपेण एतस्य विषये अत्र विचारः जनता जातः। अग्रेपि अत्र एतद्विषये अतीव शोभनतया कैयट ग्रंथं व्याचक्षाणः नागेशः यत्र तत्र स्वीयमतमपि प्रस्तौति। अत्र कैयटस्य यत् कथनं वर्तते स्वार्थाभिधातव्ये अर्थगतं निमित्तान्तरम् अपेक्षते द्रव्यं शब्देन इदं तदिति परामर्शयोग्यं वस्तु विधीयते इति उक्तं वर्तते। तत्र स्वार्थे विधातव्ये इत्यस्य स्वार्थस्य विधानं कया रीत्या भवति इति जिज्ञासायां तद्विषये किञ्चित् समाधानं कैयटेन यद्यपि न कृतं वर्तते। कैयटस्तु सामान्यरूपेण अत्र उक्तवान्, किन्तु अत्र नागेशः कथयति विशेषणतया अभिधातव्ये। स्वार्थे विशेषणतया विधातव्ये तत्र तथा भवति। अत्र अग्रेपि कथयति केचित्तु एवं व्याख्याने क्त्वा अनुपपत्ति। अत्र क्त्वा प्रत्ययस्य अनुपत्ति स्यात्। नहि प्रातिपदिक मात्रात् प्रक्रिया दशायामपि प्रवृत्ति निमित्त तदाश्रयः क्रमेण बोधा भवति। यत्र
एतेषां बोधः भवति अत्र स्वार्थत्वेन। तो जात्यादिकं शब्दः तद्विषयकाभिग्रह विषयः भूत्वा निरपेक्षः तच्छक्तिग्रहा निरपेक्षः संबद्धं कुत्सितादिद्रव्यं तत्र कथयति। तस्यैव शक्तिग्रह विषयत्वेन ग्रहेतरानपेक्षः शब्दः तत्संबद्धं द्रव्यं कथयति। तस्य शक्तिग्रह विषयत्वेन तत्रैव स्वार्थत्व व्यवहारः भवति इति केचित् पदेन अत्र उक्तवान् नागेशः। अग्रे तावत् यत् कथनं कैयटस्य वर्तते लिंगादीनामेव तत्र स्वार्थद्रव्यो विशेषत्वाभावात् यतो स्वार्थं द्रव्यं सर्वेषां तत्र भिन्न यतो यत्र एवं कथनीयम् आसीत् स्वार्थद्रव्यलिंग संख्या कारकानि एतानि पंचकानि यानि सन्ति तेषां समेषां कथनं करणीयम्। अत्र लिंगादीनाम् इति कथनं कथं कृतं वर्तते। तदा उच्यते यत् स्वार्थः द्रव्यं सर्वेषाम् एकमेव भवति किन्तु लिंगादिकं परिवर्तते एवं वचनमपि परिवर्तते संख्यापि तत्र कारकमपि परिवर्तते। यथा घट इति शब्दः पट इति शब्दः तो घटे घटत्व जातिः घट व्यक्तिः पटे पटत्व जातिः पट व्यक्तिः एतेषां तत्र स्वरूपं सर्वत्र जाति व्यक्त्योः भिन्नं न भवति किन्तु लिंगम कदाचित् भिन्नं भवति। घटस्य यथा पुंस्त्वं वर्तते फलस्य नपुंसकत्वं वर्तते मूलिका इत्यस्य स्त्रीत्वं वर्तते एवमेव भिन्नलिङ्गत्वं भवति। तथैव वचनस्यापि कदाचित् एकवचनं कदाचित् द्विवचनं कदाचित् बहुवचनम् एवं कारकावळे कदाचित् कर्मकारकं करणकारकं संप्रदानकारकं पदादिकारकं पदस्य प्रवृत्तिनिमित्तं नपुंसकम् एवं विंशतिः अत्र एकत्वं यत्र प्रवृत्तिनिमित्तातिरिक्त लिंगाभिधानं यथा नपुंसकः इत्यत्र तत्रैव अयं क्रमः इत्यन्वयः एवं रूपेण अत्र विचारः सञ्जातः। अत्र अन्यत्वाहु इति विषये यत् अन्यतु इति मतं कैयटः प्रदर्शितवान् तद्विषये नागेशः कथयति यत् भासस्वरस्य सिद्धत्वाभावात् अत्र अरुचिः कैयटेन अन्यतु इति कथनेन सूचिता वर्तते कैयटेन। एवं एतस्य एवं भूतः विचारः अत्र भगवता भाष्यकारेण कैयटेन नागेशभट्टेन च कृतः वर्तते भूतः विचारः। अग्रे तावत् तत्र भाष्यग्रन्थः भवति कथं पुनरिदं विज्ञायते कुत्सितादीनाम् अर्थः इति आह्युषित कुत्सितादि समानाधिकरण प्रातिपदिकात् इति। अर्थात सूत्रं तु कुत्सिते वर्तते अत्र सप्तम्यन्तं वर्तते अतः एतस्य अयमपि अर्थः भवितुमर्हति। कुत्सिते अर्थे अत्र प्रत्ययः भवति अयमपि अर्थः भवति कुत्सिते अर्थे वर्तमानात् प्रातिपदिकात् प्रत्ययः भवति। तो अत्र कुत्सितादीनाम् अर्थे प्रत्ययः भवतु अथवा कुत्सितादि समानाधिकरणात् प्रातिपदिकात् प्रत्ययः भवतु कीदृशः अर्थः अत्र सिद्धान्ततः करणीयः इति विषये अत्र जिज्ञासा वर्तते। अतएव इमं पक्षमुत्थाय प्रदीपकारः व्याख्याति यदा कुत्सित शब्दः भाव साधना कुत्सनं कुत्सा कुत्सितमिति अतः यदा भावे प्रत्ययः तदा कुत्सितादीनाम् अर्थे एते क प्रवृत्तयः प्रत्ययः भवन्ति इत्यर्थः तस्य जायते।
अर्थात प्रत्ययार्थः कुत्सितः प्रत्ययार्थः सिद्ध्यति। किन्तु यदा कुत्सित इति शब्दः कर्म साधनः अर्थात कर्मणि एकता प्रत्ययः, तो हि कुत्स इति धातोः यदा भावे का प्रत्ययः तदा स प्रत्ययार्थः भवति। यदा कर्मणि एकता प्रत्ययः तदा अत्र कुत्स्यते या सा कुत्सा या यत् तत् कुत्सितम् एव रूपेण वर्तते। अत्र कर्मसाधना यदा वर्तते तर्हि सः प्रकृत्यर्थः सम्पद्यते। अतएव अत्र कैयटः कथयति यदा तु कर्मसाधना कुत्स्यते इति कुत्सितं मति बुद्धि पूजार्थे मति बुद्धि इत्यादि सूत्रेण यह चकारः वर्तते तत्र चकारेण अत्र अनुक्त समुच्चयार्थात् अर्थकर्मणि वर्तमाने एकता प्रत्ययः भवति। क्रिया अवयव व्यपवर्गाश्रयो भूते क्रियावयव व्यपवर्गाश्रयः भूते वा तदा कुत्सितार्थवाचिनः कः प्रत्ययः भवति। अतः सामानाधिकरण पक्षस्य उपपत्ति सिद्धि जायते। क्रियावयव व्यपवर्गाश्रयः भूते वा यदा कुत्सितार्थवाचिनः कः प्रत्ययः भवति तदा कुत्सितार्थवाचिनः प्रातिपदिकात् कः प्रत्ययः भवति तदा कुत्सित समानाधिकरणात् प्रातिपदिकात् प्रत्ययः इति अर्थः सम्पद्यते। अत्र प्रश्नः भवति कः पुनः भक्ष्यमाणस्य प्रकृत्यर्थ विशेषण समानाधिकरणस्य विशेषः उच्यते। अत्र भक्ष्यमाणस्य प्रकृत्यर्थ विशेषण समानाधिकरण पक्षस्य च अत्र कः विशेषः उच्यते इति प्रश्नः भवति। समानाधिकरण पक्षः तो समानाधिकरण पक्षस्य उपात्त कुत्सा अनुपात्त कुत्सा वा अत्र एवं भूता अत्र कुत्सा वर्तते। उपात्त कुत्सा अत्र कुत्सः अत्र वर्तते, अनुपात्त कुत्सः वा वर्तते। तो कुत्सितत्वोपलक्षितार्थ वृत्तिः यह प्रातिपदिक विशेषः तस्मात् तत्र प्रत्ययोत्पत्तिर्भवति। एवं अत्र विचारः जायते। तत्र प्रकृत्यर्थ विशेषण पक्ष एवं तत्र प्रत्यार्थ विशेषण पक्षः एकः प्रकृत्यर्थ विशेषण पक्षः। यदा अत्र वक्ष्यमाणस्य प्रकृत्यर्थ विशेष समानाधिकरणस्य विशेषः उच्यते समानाधिकरण पक्षस्य उपात्त कुत्सः अनुपात्त कुत्सः वा कुत्सितत्वोपलक्षितार्थ वृत्तिः वर्तते तदा तस्मिन् अर्थे प्रत्ययस्य विधानं भवति। यदा प्रकृत्यर्थ विशेषण पक्षः तो तस्य अंगीकृतात् अंगीकृत कुत्सादेव प्रत्ययः भवति। अतः प्रकृत्यर्थ पक्षः अनेन जायते। फलतः प्रकृत्यर्थ विशेषण पक्षे अनुगृहीत कुत्सा पद सामानाधिकरणे अव्यय सर्वनाम शब्देभ्यः अत्र प्रत्ययस्य विधानं भवति। यथा अत्र गुणवाचकः शब्दः भवति पटुः शब्दः कुत्सितः पटुः पटुकः नीचैरयं देवदत्तः इति नीचकैः इति भवति। यदा तु अंगीकृत कुत्सा पदान्तर अप्रयोगः भवति तदा तेभ्यः एव आश्रित कुत्सेभ्यः प्रत्ययः भवति। यथा नीचकैः असकौ देवदत्तः तो नीचैः असौ देवदत्तः तत्र नीच शब्दात् असौ इत्यत्र अत्र अकच प्रत्ययः भवति। देवदत्तः इत्यत्र क प्रत्ययः भवति। तो एवं अत्र नीचकैः अत्र असकौ इति तो नीचैः असौ देवदत्तः तो तत्र कुत्सितः नीचैः असौ देवदत्तः इत्युक्ते नीचैः शब्दात्
अधः शब्दात् तत्र अकच् प्रत्ययः भवति अव्ययसर्वनाम अकच् प्राक्टेः इत्यनेन तत्र नेचैष इति शब्दम् अव्ययमादाय अधस् इति शब्दं तत्र सर्वनामत्वेन गृहीत्वा किन्तु देवदत्त शब्दः उभाभ्यां भिन्नः इति कृत्वा तस्मात् क प्रत्ययः भवति। तो एवं रूपेण एतस्य विचारः अत्र जातः। यतोहि अत्र अयं प्रश्नः कृतः आसीत् यत् कुत्सादीनाम् अर्थे अत्र प्रत्ययः भवति अथवा कुत्सादि समानाधिकरणात् प्रातिपदिकात् प्रत्ययः भवति कस्यात्र विशेषः, अतः उभय विषये अत्र विचारः करणीयः भवति। अत्र अग्रे एतस्य विषये पक्षम् उत्थाय तस्य समाधान विषये वदति पूर्वं वार्तिककारः अनन्तरं भाष्यकारः। कुत्सितादीनाम् अर्थे चेत् लिङ्गवचनानुपपत्तिः। यदा कुत्सितादीनाम् अर्थे अत्र प्रत्ययस्य विधानं क्रियते तदा किं स्यात्? यतोहि कुत्सितादीनाम् अर्थे प्रत्ययविधानात् तत्र लिङ्गविधानस्य वचनविधानस्य अनुपत्तिः स्यात्। अत्र सामान्यरूपेण केवल नपुंसकलिङ्गमेव स्यात्, सामान्यवचनतया एकवचनमेव स्यात्। उत्सर्गतः एकवचनम्, उत्सर्गतः नपुंसकलिङ्गम्। अत्र लिङ्गवचनानुपत्तिः इत्युक्ते तत्र विवक्षित लिङ्गवचनानुपत्तिः। तत्र न तस्य लिङ्गस्य तस्य वचनस्य तत्र विवक्षैव न भवति। अतः तत्र कुत्सितः पटुः इत्युक्ते पटुकम् इति स्यात्, पटुका पटुकः इति न भवितुमर्हति। एवं पटुकः इत्येव स्यात् या पटुकम् इत्येव स्यात्, पटुकौ पटुकाः इति न स्यात्। कथं न स्यात्? यतोहि कुत्सितं यः अर्थः सः एकः एव सर्वत्र वर्तते, बहुष्वपि एकस्मिन्नपि। तथैव लिङ्गमपि तथैव वर्तते, सर्वत्र तथैव स्यात्। तस्य एकत्वात् एकवचनमेव प्राप्नोति इति भाष्यकारः वदति। अत्र लिङ्गवचनानुपत्तिः इति शब्दस्य किं तात्पर्यम्? भगवान् कथयति लिङ्गस्य अनुपत्तिः वचनस्य अनुपत्तिः, किन्तु यत्र किमपि लिङ्गं नास्ति तत्रापि नपुंसकलिङ्गं भवति, तर्हि नपुंसकलिङ्गं तु स्यादेव। तर्हि कथं लिङ्गानुपत्तिः? एव यत्र किमपि कापि संख्या न भवति तत्र एकत्वसंख्या भवति, तत्र एकत्वसंख्याविधानं तत्र स्यादेव। तो कथं तत्र वचनानुपत्तिः स्यात्? अतः भवतः यत् कथनं वर्तते लिङ्गवचनानुपत्तिः तत् कथनं सिद्धान्तसम्मतं नास्ति। कैयटः तस्य तात्पर्यं वदति यत् लिङ्गवचनानुपत्तिः इत्यस्य यथेष्टं लिङ्गवचनानुपत्तिः, अर्थात् पुंस्त्वविवक्षायां पुंस्त्वं, स्त्रीत्वविवक्षायां स्त्रीत्वं, एकत्वविवक्षायां एकवचनं, द्वित्वविवक्षायां द्विवचनं, बहुत्वविवक्षायां बहुवचनं तन्न स्यात्। यथेष्टं लिङ्गवचनानुपत्तिः एतच्च उपलक्षणम्, एतत् केवलम् उपलक्षणं वर्तते। कथम् उपलक्षणम् अस्ति? यतोहि कुत्सन मात्रस्य प्रत्ययेन अभिधाने, कुत्सन मात्रस्य यदा प्रत्ययेन अभिधानं भवति तदा षष्ठ्यपि द्रव्यवाचिनः प्राप्नोति। द्रव्यवाचकः यः शब्दः तत्रैव षष्ठी स्यात्। यद्यपि गुणगुणिनोः अत्र सर्वदा सः अयम् इत्यनेन अभेदसम्बन्धः भवति, किन्तु षष्ठी तत्र न भवितुमर्हति। कथं न भवितुमर्हति? षष्ठ्या अप्रसंगः गुणवचनानां च आश्रयतः लिङ्गवचनानि, गुणवचनानाम् आश्रयतः लिङ्गवचनानि भवन्ति इति दोषपरिहारः अत्र करणीयः। तथापि निर्दोषप्रकृत्यर्थविशेषणपक्षसम्भवात् प्रत्यार्थपक्षः अत्र भाष्यकारेण न आश्रितः, यतोहि निर्दोषप्रकृत्यर्थविशेषणपक्षः अत्र सम्भवति। तर्हि प्रत्यार्थपक्षः कथं स्वीकृतः स्यात्? तथैव तस्य स्वीकरणं नास्ति इति वदति।
अतएव अत्र उच्यते कुत्सित सविधा विधेयस्य नपुंसकत्वात् लिंग स्त्रीलिंग संख्यानुपपत्ति इति यथेष्टम इति शब्द से तात्पर्य वर्तते। अस्तु तर्हि कुत्सितादि समानाधिकारणात् प्रातिपदिकात् भवतु नाम तर्हि अस्माभिः परिकल्पते कुत्सितादि समानाधिकारणात् प्रातिपदिकात् अत्र प्रत्ययः भवति इति उच्यते। तदा पुनः कश्चन अन्यः दोषः आपतति। कुत्सितादि समानाधिकरणात् इति चेत् अतिप्रसंगः यथा टावादिषु। कुत्सितादि समानाधिकरणात् प्रातिपदिकात् चेत् अत्र कादि प्रत्ययः स्युः तदापि अतिप्रसंगः स्यात्। कस्य अतिप्रसंगः स्यात्? अर्थात टावन्तः यः शब्दः वर्तते, ङीमन्तः यः शब्दः वर्तते, ङीषन्तः यः शब्दः वर्तते, तत्रापि प्रसक्तिः स्यात्। कथं च टावादिषु स्यात्? उक्तं च तत्र स्त्री समानाधिकरणात् इति चेत् भूतादिषु अतिप्रसंगः। यदा स्त्री समानाधिकरणात् प्रातिपदिकात् स्यात् तदा भूतादिषु अतिप्रसंगः स्यात्। एवं इहापि कुत्सितादि समानाधिकरणात् चेत् अतिप्रसंगः भवति। इदं घृतकम्, इदं तैलकम्, इदं शब्दादपि प्राप्नोति। इदं शब्दते इदकम् इति स्यात्। एवं कुत्सितत्व युक्तार्थात् अतिवृत्तित्वात् तथा कथनं वर्तते। एतत् अयमपि विषयः विचारणीयः भवति इति सर्वम् अभिधाय भाष्यकारः अत्र सिद्धान्तसम्मतं मतं प्रस्तौति। सः कथयत् सिद्धं तु येन कुत्सितादि वचनं तद् युक्तात् स्वार्थे प्रत्यय विधानात्। येन कुत्सितादि वचनं सिद्धं, कुत्सितादि वचनं येन सिद्धं भवति तद् युक्तात् प्रातिपदिकात् स्वार्थे प्रत्ययस्य विधानं भवति इति प्रदीपकारस्य आशयः क्षम्यताम्। अतः एव भाष्यकारः वार्तिककारस्य आशयं प्रकाशयन् कथयति। सिद्धमेतत् कथं येन कुत्सितादयः अर्थाः गम्यन्ते तद्युक्तात् स्वार्थे प्रत्ययः भवति एवं रूपेण अत्र वक्तव्यम्। प्रश्नः भवति, सिद्धं तु भवितुमर्हति किन्तु सूत्रभेदस्य आपत्तिः स्यात्। तादृशसूत्रे तत्र निवेशः करणीयः स्यात्। यतोहि अत्र कुत्सिते इति सूत्रं वर्तते। अत्र किं स्यात्? कुत्साद्युक्तात् इति स्यात्। कुत्साद्युक्तात् प्रातिपदिकात् स्वार्थे प्रत्ययः भवति इति अर्थः स्यात्। तर्हि सूत्रभेदः स्यात्। भाष्यकारः सूत्रभेदं तावन्न स्वीकरोति यावत् किमपि मुख्यं समाधानम् अपेक्षितं न भवति। अतः सूत्रस्य यादृशं स्वरूपं तादृशं स्वरूपं मन्यते भाष्यकारः। तदेव भाष्यकारः कथयति यथा अन्यासमेव अस्तु, यथा सूत्रस्वरूपं वर्तते तैव सूत्रस्वरूपं भवति, तत्र किमपि अधिकं न करणीयं वर्तते। तदा उच्यते ननु चोक्तं कुत्सितादिना वर्तते चेत् लिङ्गवचनानुपत्तिः इति भवान् अत्र शङ्कितवान्। उच्यते नायं दोषः, अत्र दोषः न भवति। कथं दोषः न भवति? यतोहि अयं कुत्सितः अर्थः प्रत्ययार्थः नास्ति। तर्हि किमर्थमस्ति? उच्यते प्रकृत्यर्थविशेषणमेतत्। एतत् प्रकृत्यर्थस्य विशेषणं भवति। अर्थात् कुत्सितादिषु अर्थेषु वर्तमानं यत् प्रातिपदिकं तस्मात् कादयः प्रत्ययः भवन्ति इति रूपति सूत्रस्य अर्थः। प्रश्नः भवति कस्मिन् अर्थे भवन्ति? तदा उत्तरं भवति स्वार्थे इति। स्वार्थे इत्यस्य तात्पर्यं किं भवति? स्वार्थिकाश्च प्रकृतितः लिङ्गवचनानि अनुवर्तन्ते। अत्र स्वार्थिकाः ये भवन्ति ते प्रकृतितः
लिंगवचनानां तत्र तत्र प्रकृत्यर्थस्य या प्रकृतेः या लिंगम यद् वचनं तदेव अत्र तस्य प्रत्ययान्तस्य भवति। एतदेव प्रकृतः लिंगवचनानि अनुवर्तन्ते इत्यस्य तात्पर्यम्। तो इत्थम् अतीव सम्यक्तया एतत् सूत्रम् अत्र भाष्यकारेण कैयटेन नागेशभट्टेन च व्याख्यातं वर्तते। अस्तु तावत्। अग्रे सूत्रं वर्तते ठाजादावूर्ध्वं द्वितीया दचः इति सूत्रमस्ति। इति सूत्रस्य किं तात्पर्यम् एतद्विषये काशिकाकारः किं वदति तद् विलोकयामः। काशिकः कथयति ठाजादावूर्ध्वं द्वितीया दचः इत्यस्मिन् सूत्रे अत्र लोपः इत्यस्य अनुवर्तनं भवति। यतोहि एतस्मात् पूर्वं सूत्रं वर्तते अजिनान्तस्योत्तरपदलोपश्च तत्र क्वचित् एकदेशोऽप्यनुवर्तते इति रीत्या अत्र लोपश्च इति अनुवर्तते। तत्र सूत्रस्य अर्थः भवति यत् अस्मिन् प्रकरणे यः यष्ठः अजादिश्च प्रत्ययः तस्मिन् परतः प्रकृतेः द्वितीयात् अचः ऊर्ध्वं यत् शब्दस्वरूपं तस्य लोपः भवति। अर्थात एतस्मिन् प्रकरणे यः ठ प्रत्ययः यश्च कश्चिन् अजादि प्रत्ययः तस्मिन् प्रत्यये परे प्रकृतेः यः द्वितीयः अच भवति ततः ऊर्ध्वं यत् शब्दस्य स्वरूपं भवति तस्य लोपः भवति। अत्र ऊर्ध्वग्रहणं सर्वलोपार्थं वर्तते। ततो ऊर्ध्वं यथा अत्र अनुकंपितः देवदत्तः, तो अनुकंपितः देवदत्तः अत्र देवदत्त इति शब्दे अत्र कस्य लोपः भवति। तो अस्मिन् प्रकरणे अत्र प्रत्ययः कः वर्तते ठक् प्रत्ययः। तो ठक् प्रत्ययः अजादि भवति। तस्मिन् प्रत्यये परे अत्र यः द्वितीयः अच् द्वितीयात् अचः ऊर्ध्वं द्वितीयः अचः भवति देवदत्तः इत्यत्र देव इति आदितः। तत्र तस्य द्वितीयात् अचः पूर्वं यत् स्वरूपं वर्तते तस्य लोपः भवति। तत्र द्वितीयात् अचः ऊर्ध्वम् अर्थात द्वितीयात् दचः अनन्तरं यत् वर्तते तस्य लोपः भवति। द्वितीयः च देव इत्यस्य वकारघटकः अकारः द्वितीयः तस्य अनन्तरं यद् वर्तते दत्त इति शब्दः तस्य लोपः भवति। तेन देव इति शब्दः अत्र अवशिष्टः भवति। अतः अत्र देविकः एवमेव यदा अत्र ईसुन् प्रत्ययः तदा देवीयः, यदा अत्र अन्यः प्रत्ययः वर्तते लिच् प्रत्ययः वर्तते तदा देविलः, इलच् प्रत्ययः तदा देविलः इति भवति। एवं देविकः देवीयः देविलः एते प्रयोगाः भवन्ति। कस्मिन् अर्थे अनुकम्पिते अर्थे। यतोहि अत्र अनुकम्पितः इत्यपि अर्थः अत्र भवति। कथम् अत्र अनुकम्पायाम् इति सूत्रं वर्तते तस्मात् अत्र प्रवर्तते। एवं यज्ञियः यज्ञिकः यज्ञिकः यज्ञिलः उपडः उपकः उपीयः उपलिः उपिलः उपिकः एवं ठग्रहणस्यापि प्रयोगः भवति। ठग्रहणम् उकः विशेषणं तेन द्वितीयत्वे क विधानार्थं वर्तते। अजादिलक्षणे च माथितिकादिवत् अत्र प्रसंगः भवति।
यदा अत्र वायुदत्तः इत्यत्र वायुकः केवलं दत्त इति शब्दस्य लोपः भवति, तो वायुकः इति भवति। एवं पितृदत्तः इत्यत्र पितृकः एव भवति। चतुर्थाद् अच ऊर्ध्वस्य लोपः वक्तव्यः। चतुर्थाद् अचः ऊर्ध्वस्यापि लोप विषये अत्र कल्पनं वर्तते। यदा अत्र बृहस्पतिदत्तः, तो बृहस्पतिदत्तः इत्यत्र बृहपति इति एते चत्वारः अचः वर्तन्ते। ततः ऊर्ध्वं किं भवति? दत्त इति भवति। तस्य लोपः भवति अत्र। तेन बृहस्पति अनुकंपितः बृहस्पति दत्तः इति बृहस्पतिकः बृहस्पतियः बृहस्पतिलः इति भवति। अनजादौ विभाषा लोपो वक्तव्यः। यः अनजादि भवति तत्र लोपस्तु भवति, किन्तु वैकल्पिकः लोपः तत्र जायते। तो एवं तत्र देवदत्तकः देवकः, यज्ञदत्तः यज्ञदत्तकः। तो एवं यदा विचार्यते तदा दोषः न भवति। अनजादौ विभाषा लोपो वक्तव्यः इत्यपि एकं वार्तिकं वर्तते। अत्र अनजादिः अनजादौ विभाषा लोपः वक्तव्यः। यः अनजादि भवति, यथा देवदत्त शब्दः अनजादि भवति, हलादि वर्तते। अत्र वैकल्पिकः लोकः, एकदा लोपः भवति एकदा न भवति। तदा देवदत्तकः इत्येव भवति, देवकः इत्येव भवति, यज्ञदत्तकः इत्येव भवति, यज्ञकः अपि भवति। यदा पूर्वं पदस्य च एवं उच्यते, यदा लोपः पूर्वपदश्च ठाजादौ अनजादौ च वक्तव्यः इत्यपि वार्तिकमस्ति। यदा अत्र दत्त शब्दात् अत्र ठक् प्रत्ययः दत्तिकः, इलच् प्रत्ययः दत्तिलः, यच् इति दत्तियः, क प्रत्ययः दत्तकः इति भवति। पूर्वपदस्य लोपः भवति। विना प्रत्ययेन पूर्वप्रत्ययोर्विभाषा लोपो वक्तव्यः। प्रत्ययं विनापि पूर्वोत्तरपदयोः विकल्पने लोपः अत्र वक्तुं शक्यते। देवदत्तः दत्तः देवः इति वा उभयमपि भवति। उवर्णात् ल इलस्य च, उवर्णान्तात् शब्दात् अत्र ल प्रत्ययः इल प्रत्ययश्च भवति। यथा भानुदत्तः भानुलः, अत्र भानुदत्त शब्दात् तत्र उलच् प्रत्ययः जातः। एवं वसुदत्तः असौ इति वसुलः। एवं अग्रे तावत् उच्यते चतुर्थाद् अनजादौ च लोपः पूर्वपदश्च अप्रत्यये तथा वेष्ट उवर्णा ल इलस्य च। चतुर्थात् अनजादौ च लोपः पूर्वपदस्य च। यः चतुर्थः भवति अनजादि भवति तदा पूर्वपदस्य तत्र लोपः भवति। अप्रत्यये तथा वा इष्टः, अप्रत्यय विषये तत्र वैकल्पिकः अयं विधिः भवति। उवर्णात् तावत् ल इति भवति, इल इति भवति। एवं रूपेण एषः कार्यकर्तृ उपात्तः। द्वितीयात् अचः लोपे संध्यक्षर द्वितीयत्वे तदादेर्लोपवचनम् इति वार्तिकं वर्तते। यस्य लहोडः लहिकः कहोडः कहिकः एते अत्र कथिताः वर्तन्ते प्रयोगाः। अपरम् अग्रे तत्र एकाक्षर पूर्वपदानाम् उत्तरपदलोपो वक्तव्यः इति वार्तिकं वर्तते। यदा अत्र वागाशी शब्दः वर्तते, तस्य एकाक्षर पूर्वपदानां येषां तत्र 11 अत्र एकाक्षर पूर्वपदानाम् उत्तरपदलोपः वक्तव्यः। वागास्य तत्र वागाशी, वागाशी इत्यत्र एकाक्षरं पूर्वपदं येषां ते एकाक्षर पूर्वपदा एवं उत्तर वागाशी इति शब्दः, वाचिक इति शब्दः, श्रुचिक इति शब्दः, त्वचिक इति शब्दः इति सर्वे शब्दाः वर्तन्ते। तत्र अत्र इक प्रत्ययः ठक् प्रत्ययः यथा वाचिकः सूचिकः त्वचिकः। कथं षडङ्गुलिदत्त षडिकः इति
अयं प्रयोगः कथं सिद्ध्यति तयुते षष्ठजादि वचनात् सिद्धम् शशः ठच प्रत्यांतम आदाय एवं भूतः अत्र प्रयोगः संजातः। तो इत्थं काशिकाकारः एतस्य सूत्रस्य सम्यक् व्याख्यानं करोति। भाष्यदृष्ट्या कीदृशः विचारः इति विषये वयम् आगामिनि दिने जानीमः। अद्य अत्रैव तत्र विरमामः। सर्वेभ्यो नमः। जयतु संस्कृतम्, जयतु भारतम्, जयतु संस्कृतम्।